योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां संजीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। यः परमात्मा अस्माकं सकलविधबुद्धिः प्रेरयति, सर्वाणि इन्द्रियाणि प्रवर्तयति, तस्य परमात्मनः श्रेष्ठं तेजः ध्यायन्तः वयम् अद्य सुनीता मातुः जन्मदिन शुभावसरे साध्व्याः सुनीता मातुः सर्वविधं सौभाग्यं वर्धताम्, आरोग्यम् ऐश्वर्यञ्च वर्धताम्, नियमनशक्तिः एवं सकल कार्यसाधकत्वं वर्धताम् इति वयम् आशास्महे। महावतार संकल्प योगिनी सत्यदर्शिनी सुनीता पातु नः साध्वी सर्वताप प्रणाशिनी। महावतार संकल्प सुनीता योगिनी माता। महावतार गुरु आचार्य अनुसारेण गुरुसंकल्पः पूर्णः भवतु इति सुनीता माता संकल्पं करोति। निरन्तरं योगसाधनं करोति माता। योगेन सर्वेषां मनः सावधानं करोति, चिन्तारहितं करोति माता। स्वयोगशक्त्या सत्यं पश्यति माता, सत्यदर्शिनी सत्यं पश्यति, अतः सत्यदर्शिनी। सत्यं दर्शयति च माता। एवं सा सुनीता माता